नमस्कारः। वार्तावली रसपायिनः प्रियदर्शकाः अभिवादनम्। अहमस्मि सत्यप्रिया, इयं चास्ति रेखा मदीया सहयोगिनी। ममापि अभिवादनं स्वीकुर्वन्तु दर्शकाः। सत्यप्रिये पर्जन्यकालः प्रवर्तते, प्रकृतिश्च हरितमलसिता आनन्दोल्लासकारिणी दरीदृश्यते। सत्यं, वर्षर्तुः एषः सकलेभ्यः आमोदकरः। संस्कृतसुभाषितेषु चापि ऋतुरेषः लक्षणीयस्थानम् आधत्ते, यथा च अत्र अद्यतनं सुभाषितम्। भद्रकृतं मौनं कूकिलैर्जलदागमे, दर्दुरा यत्र गायन्ते तत्र मौनं हि शोभनम्। वर्षा ऋतु में कोकिल मौन रहते हैं, यह बहुत ठीक है, क्योंकि जहां मेंढक गायन करते हैं वहां मौन रहने से ही शोभा होती है। बुद्धिमान व्यक्ति मूर्खों के सामने मौन ही रहे। The wise remain silent when fools speak, just as during the rainy season the nightingale remains silent because frogs croak aloud. दर्दुराः यत्र गायन्ति तत्र मौनं हि शोभनम्। सार्थमेतत् वचनम्। अद्यत्वे तु राजकीये सामाजिके चापि जीवने दर्दुराः इव अविवेकिनः जनाः एव प्राचुर्यं भजन्ते। तेषां चैव कारणात् जगति सर्वत्र नानाविधघटनाः वृत्तरूपताम् आवहन्ति। जर्मनी देशे हेम्बर्ग नगरे द्विदिवसीये जी विंशति राष्ट्रवर्गस्य शिखर सम्मेलने मुख्यरूपेण आतंकवाद ऋतुपरिवर्तन वैश्विक व्यापार सम्बद्धाः विषयाः परिचर्चिताः। एतत्पूर्वं ब्रिक्स देशीय नेतॄणाम् उपवेशनं समाकारितम्। तत्राभिभाषमाणेन प्रधानमन्त्रिणा नरेन्द्र मोदिना आतंकवादं विरुध्य सम्भूय कार्याचरणाय समाकारितम्। प्रधानमन्त्रिणो नरेन्द्र मोदिना इस्रायल देशीय ऐतिहासिक यात्रावधौ उभयोर्देशयोर्मध्ये नैकसन्धयो भूवन्। भारतम् इस्रायलं चान्तरा कृषि विज्ञान प्रौद्योगिक्यन्तरिक्ष जलसंरक्षण समेषु महत्वाधायि क्षेत्रेषु आहत्य सप्तसन्धयो जाताः। प्रधानमन्त्री अवोचत् यद् आतंकिशक्तिभ्यः निस्तर्तुम् उभयदेशाभ्याम् एकीभूय व्यवहर्तव्यम्। असम मणिपुर अरुणाचल प्रदेशेषु तुमुलवृष्टिकारणात् जनजीवनं दुष्प्रभावितम्। असमराज्यस्य अष्टसु जनपदेषु प्रायः 4,00,000 जनाः जलप्लाव प्रभाविताः। अरुणाचल प्रदेशे भूयो वृष्टिकारणात् भूस्खलनाच्च 15,00,000 संख्याके राष्ट्रिय राजमार्गे राजधानी मिटानगरं यावत् सड़क सम्पर्क व्यवच्छिन्नः। हिमाचल प्रदेशे हरियाणा दिल्ल्युत्तर प्रदेशान् समेत्य उत्तर भारतस्य अधिकतर भूभागेषु प्रवृत् समागता अस्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना राष्ट्रपति प्रणव मुखर्जिनम् आदृत्य लिखितं प्रेसिडेंट प्रणव मुखर्जी ए स्टेट्समैन इति पुस्तकं विमोचितम्। स्वीय भावुक संबोधने प्रधानमन्त्री राष्ट्रपति प्रणव मुखर्जिनः मार्गदर्शनं पितृतुल्यम् अमन्यत। सूचना प्रसारण मन्त्रिणा एम वेंकैया नायडुना डीडी न्यूज वाहिन्याः अभिनव जालपुटस्य लोकार्पणं व्यधायि। क्षेत्रीय वार्ता घटकानां सम्मेलने क्षेत्रीय भाषाभिः सूचना प्रापणे एषां घटकानां भूमिकायाः प्रामुख्यं तेन प्रतिपादितम्। हिजबुल मुजाहिदीन प्रमुखः सईद सलाउद्दीनः पाकिस्तानस्य कस्यांचित् दृश्यप्रसारवाहिन्यां स्वीकृतवान् यत् तदीय सङ्घटनं पाकिस्तानात् सहायं लभते। सैयद सलाहुद्दीनस्य काश्मीर आतंकतथ्य स्वीकरणेन पाकिस्तानात् छद्मचरितं प्रकाशितम्। सलाहुद्दीनम् अन्ताराष्ट्रिय आतंकवादित्वेन घोषयितुं विहित पदक्षेपः नितरां समीचीनः इति भारतेन प्रतिपादितम्। जमैका मध्ये पञ्चम्याम् अन्तिमायां च एकदिवसीय क्रिकेट स्पर्धायां भारतेन वेस्टइंडीज दलं अष्ट क्रीडकः नौचित्वा स्पर्धा श्रृंखला विजिता। नायकः विराट कोहली अभिजित शतकीय क्रीडार्थं स्पर्धा पुरुषत्वेन सम्मानितः। अद्य वर्षर्तोः चर्चा प्रसंगेन स्मराम्यहं यदस्मिन् ऋतौ सर्वैः शरीररक्षा स्वास्थ्यरक्षा च अवश्यं करणीया, यतो हि शरीरमाद्यं खलु धर्मसाधनम्। रेखे, आयुर्वेद सदृशाः नैके ग्रन्थाः अस्मिन् विषये साङ्गोपाङ्गं विवेचयन्ति। अद्य त्रिज्या प्रभागेऽपि आयुर्वेदस्य मर्मज्ञः तथा च शरीरविज्ञानक्षेत्रे कृतभूरिश्रमः डाक्टर् मञ्जुनाथ महोदयः अस्माभिः सह विद्यते। महोदय, वार्तावल्यां भवतां हार्दं स्वागतम्।
वयं ज्ञातुम् इच्छामः यत् संस्कृते कथं भवतां रुचिः समुपजाता। नमस्कारः। मैं संस्कृत क्या ज्ञान में या मेरा कोई कन्वेंशनल स्टडी नहीं है, मगर फिर भी आई हैव ए स्पिरिचुअल बैकग्राउंड इन माय ऑर्थोडॉक्स फैमिली। आई हैव गॉट द अपॉर्चुनिटी बाय गॉड्स मर्सी, माता पिता के आशीर्वाद से मुझे ऋग्वेद पढ़ने का एक मौका मिला। मेरे गुरु जो थे उनका नाम है श्रीमान व्यासराव जी, तो उन्होंने मुझे वेद सिखाने का एक मौका दे दिया और उसके साथ साथ मुझे एक अवसर मिला कि मैं आयुर्वेद शास्त्र में भी पढ़ना मेरा मौका मिल गया। सो दैट विच फेच्ड मी टू ग्रो माई सेल्फ बोथ स्पिरिचुअली एंड एज वेल एज इमोशनली एंड एज वेल एज द मोस्ट कॉन्शियसली। महोदय, अत्र योगः पाठ्यते, तर्हि योगेन सह अत्र शारीरिकविज्ञानमपि पाठ्यते खलु, तर्हि तस्मिन् विषये अपि वयं किञ्चित् ज्ञातुम् इच्छामः। किम् इत्युक्ते शरीररचना, ह्यूमन् बाडि वाट् वि काल् इट् एज़् आर् शरीररचनाशास्त्र एण्ड् योगा। योगा एज़् यु नो इट् इस् एय्ट् फोल्ड् स्टेप्स्, इट् इस् अष्टाङ्गयोग। सो इन् देट् यमनियम आसन प्राणायाम प्रत्याहार धारण ध्यान एंड समाधि, दीज आर दी एट लिम्स ऑफ अष्टांग योग। बट दिस अष्टांग योग इज स्पेसिफिकली फॉर दिस बॉडी। ए पर्सन हू फॉलोज योग शास्त्र ही मस्ट इनेविटेबली हैव द नॉलेज ऑफ शरीर रचना, दैट इज शरीर रचना शास्त्र और ह्यूमन अनाटमी वॉट वी कैन से। दिस शरीर रचना शास्त्र हाउ इट इज स्ट्रक्चर्ड इन अवर बॉडी एंड वॉट इज द रिलेशनशिप बिटवीन दिस ह्यूमन बॉडी एंड योगशास्त्र, दैट बिकम्स द इनेविटेबल पार्ट ऑफ अवर जर्नी इन स्पिरिचुअलिटी। देर आई कैन गिव यू एज वी हैव द षट चक्रास एज द बेसिस ऑफ अवर एग्जिस्टेंस इन योगशास्त्र। सो दीज षट चक्रास आर कंपेयर टू मॉडर्न अनाटमी। सी दीज षट चक्रास हाउ दे आर कनेक्टेड टू मॉडर्न अनाटमी एंड मॉडर्न अनाटमी स्पीक्स अबाउट ओनली द ग्लैंड्स इन द बॉडी। So they are called as ductless gland. You might have studied in your high school that there are 7 ductless glands in the body. These 7 ductless glands are there in the body. Where it is, you just know that it is there in the textbook, that's all. You have not realized or experienced those ductless glands functions there. Modern anatomists, they say only about the glands. They give the structural details, functional details, that's all. Physiology, that's all of that. But there is something beyond that. That can be explained only by Yoga Shastra. Where a person who has the background of yoga and as well as spirituality and in addition to that modern anatomy knowledge can mix these two knowledge and combine them and give it in a very beautiful way. I can show you with the example there, with the practical experience. This is the human skull, as everybody knows. This is the skull cap, what you have. But here, it is not only you have the details of, see, the whole brain is situated here. Whole brain is situated here and there is a big hole here down. This is the place we call it as foramen magnum, where the spinal cord is going to come down. When this spinal cord comes down and it travels in the spinal column, or we call it as vertebral canal, there are so many important features inside this, which is very, very spiritual. So this we need to know. As I told you, it is Mooladhara, Swadhisthana, Manipura, Anahata, Vishuddhi, Ajna and Sahasrara Chakra. This Ajna and Sahasrara Chakra that is situated in the cranium. This cranium is the most important knowledge what we should have. Each and every yoga sadhakas must know where is this Sahasrara and where is this Ajna Chakra. Ajna Chakra, which is most important chakra there, what is very importantly highlighted here, if you see the tip of my finger, this is the place of Ajna Chakra. And the bulb, I told you, all the glands in our body are like bulbs. This bulb is knowledge, the knowledge of only bulb is not sufficient there. We need to know where the switch is situated. Here is the switch where Bhrumadhya. Bhrumadhya is the switch of Ajna Chakra and the bulb is situated here. Where the situated bulb is there, it has to glow, means we have to activate this. So that's why Mulecha Nabhav Hridaya Indrayonihi Bhrumadhyam Urdhav Dvishadantakeshu, it says. You can see some beautiful, important another aspect here. In the cranium, middle cranial fossa, you have this pituitary fossa. Pituitary fossa is the place for pituitary gland. Pituitary gland, we compare this to Sahasrara Chakra.
Sahasrara chakra is compared to pituitary gland. And if you closely look into this, here it looks like a Yajnakunda. It is exactly like a Yajnakunda, because this Yajnakunda is there where the peak of a sadhaka, when he does this sadhana, when he reaches to this pituitary chakra there or Sahasrara chakra, whatever he does, he is going to go beyond this chakra. That means Sahasrara chakra, he is going to do Vedana. Vedana of this Sahasrara chakra is nothing but ultimate. This point we call it as Brahma. The same in Yoga Shastra we call it as Brahmarandra. This Brahmarandra is one of the important point where a person should go, reach to this level, and from here, if the body or the soul leaves this Sharira through this, means that is only salvation. This is the beauty of Yoga Shastra. If you know anatomy, then only you can relate this to the Yoga Shastra there. This is our human vertebral column. This is the axis, and axis looks like very important structure, that is, it resembles completely, the axis resembles like a kurma. Kurma means it is nothing but tortoise. This is the head of the tortoise. We call this as odontoid process. When you take up this kurma avatara here, we can completely compare this vertebrae, which is compared to the kurma avatara there. Because what is kurma avatara speciality is, in our samudramatana, in our shastras, what it says, daityas and danavas started churning the ocean. That is samudramatana. Between daityas and danavas, because the evil force is there in us also, and even the good forces are there in us also. That means we are doing that mathana inside us also. Inside us, that samudra mathana will be going on. Not just it is happening outside, it is happening inside us. Because daitya buddhi is also there in this sharira, and even sattvika buddhi is also there in this sharira. Sometimes we get completely caught up in duality, because it is told in Bhagavad Gita also, we have to Dvandva Mohena Bharata, he says. That means Ichha Dvesha Samuttena, he says. Ichha and Dvesha, Sukha and Dukkha, all these are the Dvandvas of life. We have to come out of this Dvandva. When we have to come out of this Dvandva, we will be fixed sometimes, and our mind is going to go sometime depressed. This depression we compare it to Mandara Parvata there. While churning, the Mandara Parvata started to sink down. When it started sinking down, Lord Vishnu came in the form of Kurma and he lifted that Mandara Parvata there. In our body also, every day when this Samudramatana happens or Shastramatana what happens, there all the chances are there that we are going to go down. So depressed Mandara, Mandara means mind here, we can compare it to. So this mind that which depresses down, it has to be lifted. And this is the axis, that is the Kurma, which is going to help us to lift the mind. This is the beauty of anatomy and as well as the spirituality here. Mahodaya, Ayurveda ka visheshata vartate ya adhunika chikitsa paramparayam na vartate? Samichinam prashnam. What is there in Ayurveda and what is there in modern medicine? Modern medicine is something which has got the history of just 300 years. Whereas Ayurveda Shastra, it is anadi. There are these so many things, concepts we need to accept Ayurveda as a Shastra. When we say that Ayurveda as a medical science, we have to accept so many things. Anaditva, Apaurusheyatva and Nityatva. These are the three concepts which we have to accept in Ayurveda Shastra. Whereas in modern medicine, its development is from just 300 years. But before that also, people were living and humans were living and they were having the treatments. But it was Ayurveda Shastra which used to give the knowledge about complete system of life actually. It is not only medical science. Ayurveda is not a medical science just at all. It is the science of life or the knowledge of life. That's why it is called as Ayuhu Vedayati Iti Ayurveda. Because where it is told Ayurveda Shastra? Because in Ayurveda Shastra only, it mentions how the knowledge came to the Rishi Munis. How did they know all about the Sharira Rachana Shastra, Sharira Kriya Shastra and Sharira Roga Vijnana? Everything it is mentioned in Ayurveda. How did they know? They all had the knowledge from the beginning. That means they had this knowledge. It was manifested just through the Rishi Munis, because it is told Maharshayaste Dadrushuhu Yathavat Jnana Chakshusha, it mentions. Jnana Chakshusha means they had in the transcendental state, all the knowledge got revealed. See, when they are here, because they had the main intention just to keep the living being happy or healthy life.
This is the main intention of Ayurveda. What we say in modern medicine, prevention is better than cure. This was coined just recently, prevention is better than cure. But Ayurveda had been saying the same thing from thousands and thousands of years ago. That is, swastasya swasthya rakshanam, aturasya roga parimarjanam. This is the main theme of Ayurveda, main aim and motto of Ayurveda is swastasya swasthya rakshanam, to protect the health of a healthy person and to get the disease cured of the ill person. स्वीयानुपम वक्तृत्वेन अनायासेन एव चेतो हरति डॉक्टर मंजुनाथः अतीव वैज्ञानिक दृष्ट्या शारीरिक संरचनायाः निरूपणं कृतं सुबोधरीत्या व्याख्यापितं व्याख्यापितं इति शब्दः तु भूतकालवाचकः परं यदि भविष्यत्कालवाचकः शब्दः प्रयोक्तव्यः स्यात् तर्हि किं भविष्यति ऐ भूत भविष्य संभ्रान्ते सत्यप्रिये वर्तमानकाले अवतिष्ठस्व अवलोकय च अद्यतनम् अस्माकीनं शिक्षणक्रमं तत्र भ्रान्तिः त्वदीया प्रशमं गमिष्यति नमस्कारः वार्तावल्यः संस्कृतशिक्षणक्रमे अद्य पुनः भवतां भवतीनां च हार्दं स्वागतं पूर्वकक्षायां वयं संस्कृतवाक्यानां प्रयोगविषये पठितवन्तः अद्य पुनः संस्कृतवाक्यानामेव प्रयोगं करिष्यामः एका भवति भूतकालिकी क्रिया अपरा च भवति भविष्यत्कालिकी क्रिया यथा आसीत् भूतकाले भविष्यत्काले भवति भविष्यति यथा एषा कलिका आसीत् एषा एषः कुड्मूलः आसीत् एतत् पुष्पं भविष्यति एतत् इतः पूर्वम् एषा लेखनी अधुना इतः परम् एषा लेखनी पूर्णा भविष्यति एषा लेखनी अधुना पूर्णा भविष्यति कदलीफलम् इतः पूर्वं कदलीफलं पक्वं नासीत् इतः परं कदलीफलं पूर्णं पक्वं भविष्यति पूर्णं सम्यक् इतः पूर्वम् आसीत् इतः परं भविष्यति एवं हि इतः पूर्वम् आसम् इतः परं भविष्यामि यथा अहम् इतः पूर्वं छात्रः आसम् इतः परम् अहं शिक्षकः भविष्यामि अहम् इतः पूर्वं कर्मचारी आसम् इतः परम् अहम् अधिकारी भविष्यामि शोभनम् एते शब्दाः सन्ति भवन्तः शब्दानां तत्र वाक्यनिर्माणं कुर्वन्तु सर्वे मिलित्वा इतः पूर्वं बाला आसीत् इतः परं युवती भविष्यति शोभनं मिलित्वा वदतु शोभनम् इतः पूर्वम् इतः परम् इतः पूर्वम् भविष्यति इतः पूर्वम् इतः पूर्वम् परम् इतः पूर्वं हिंदी भाषां पठितवान् इतः परं संस्कृतं पठिष्यति शोभनम् साम्प्रतम् एकं गीतं बीजमासीदितः पूर्वं परं वृक्षो भविष्यति कलिकासीदितः पूर्वं परं पुष्पं भविष्यति शिशुरासीदितः पूर्वं परं बालो भविष्यति बाल आसीदितः पूर्वं परं युवा भविष्यति युवा आसीदितः पूर्वं परं प्रौढः भविष्यति प्रौढ आसीदितः पूर्वं
परम वृद्धो भविष्यति ज्ञान वृद्धो वयो वृद्धा प्राज्ञा विज्ञा भविष्यति ग्रीष्म आसीदितः पूर्वम् परम वृष्टि भविष्यति बीजमासी दिता पूर्वम् परम वृक्षो भविष्यति साधु संपन्ना यम कक्षा आगामी सप्ताहे पुनः समागमिष्यामः तावत् पर्यन्तम् नमस्कारः नमस्कारः सत्यमेव उक्तम् आसीत् त्वया भ्रान्तिः मे प्रशान्ता परं चिन्तयामि यत् अस्मदीय दर्शकाः मा सम्भ्रान्ताः स्युः किमेतत् जाने भवती गीतस्पर्धानिर्णयं विषये सङ्केतयति अद्य तु निर्णयः उद्घोषणीयः अपि त्वं सूचयसि अथवा मया सूचनीयम् अलम् औत्सुक्येन सूचयाम्यहम् मीत ना मिला इति गीतस्य अनुवादस्पर्धायाम् अद्य विजेता अस्ति झारखण्डे नेतरहाटस्थलीयः विन्ध्याचल पाण्डेयः नेत्र शान्तिः नास्ति गृहे शान्तिरे नास्ति बहे शान्तिः नास्ति बहे शान्तिः नास्ति गृहे शान्तिरे चित्तं मम अवनौ क्वचिदपि आकाशे तमृगं नगरे नगरे प्रतिमार्गम् प्रतिविध्यपाशम् पुनः मिल नेत्रे मित्रन्नामिलाद्रे मनस मित्रन्ना स्वीकुर्वन्तु अभिनन्दनानि विजेत्रिवर ऐषमः स्पर्धायाः वैशिष्ट्यमासीत् नवनवीनस्पर्धकानाम् उत्साहपूर्णः सहभागः दर्शकाः अमुमेव उत्साहम् अवलम्ब्य आगामि गीतमपि अनूद्य प्रेषयन्तु गीतमस्ति कोरा कागज था ये मन मेरा लिख लिया नाम इस पे तेरा सुना आंगन था जीवन मेरा बस गया प्यार इसमें तेरा गीतमिदं भवद्भिः गेयतानुकूल मौलिकानुवाद पूर्वकं जुलाई मासे सप्तदश दिनांकं यावत् अस्मभ्यं प्रेषणीयम् स्पर्धा निर्णयश्च ततोग्रे द्वाविंशे दिनांके घोषयिष्यते सम्प्रति च वार्तावलीय परम्परानुरूपं पत्रचर्चाक्रमः देवा बुधेलिया लिखति यत् वार्तावल्याः विगतांके खलनायकस्य अमरीशपुरेः विषयकः कार्यक्रमः बहु रुचिकरो वर्तत महाकवेः कालिदासस्य जीवनं वाङ्मयं च दृष्ट्वापि बहु आनन्दः जातः धन्यवादः महोदय वार्तावल्याम् अनुरक्तः अपरो दर्शकः वेदप्रकाशः सूचयति यत् कार्यक्रमोऽयं संस्कृतक्षेत्रे अभिनवं किमपि विधातुं मत्कृते प्रेरणारूपः बहुविधसंस्कृतशब्दैः सुघटिता वार्तावली नूनम् उद्बोधिका अर्थवती च वर्तते अस्मदीय ट्विटर फेसबुक माध्यमाभ्यामपि भवतां भूयो भूयः प्रतिक्रियाः अधिगम्य वर्धितोत्साहाः वयम् तदर्थं च कृतज्ञता ज्ञापनाय अस्मदीयः शब्दसञ्चयः नास्ति अलम् तथ्यमेतत् इदानीं च प्रयामः वयम् आगामिनम् अङ्कमादाय पुनरागमनाय नमो नमः, नमः।
Yo, and I'm a fast and I am a big,